कार्यं करोमि। वेदान्तसारे अस्माभिः कुत्र पठ्यमानम् इत्युक्ते तत्त्वमसि इति महावाक्यस्य विषये अस्माभिः पठ्यमानमस्ति। तत्र तत्त्वमसि इति महावाक्यस्य तात्पर्यार्थस्तु अभेदः एव। तम् अभेदं सूचयितुं सम्बन्धत्रयम् अत्र आद्रियते। एकं तु सामानाधिकरण्यं, पदयोः सामानाधिकरण्यं, द्वितीयं पदार्थयोः विशेषणविशेष्यभावः, तृतीयः सम्बन्धः अस्ति लक्ष्यलक्षणभावः इति। तत्र लक्ष्यलक्षणभावे तृतीये सम्बन्धे वयं स्मः। सत्यं खलु? तत्र सोऽयं देवदत्तः इति उदाहरणमादृत्य तत्त्वमसि इति महावाक्यस्य समन्वयः क्रियमाणः अस्ति। तर्हि सोऽयं देवदत्तः इत्यत्र तथैव तत्त्वमसि इत्यत्र च कीदृशी लक्षणा स्वीकृता अस्ति इत्यस्मिन् प्रश्ने क्रियमाणे लक्षणा विषये अस्माभिः प्रथमतया ज्ञातव्यं भविष्यति। तस्मात् कारणात् लक्षणा नाम का इत्येतत् अस्माभिः प्रथमं दृश्यते। तत्र वृत्तिश्च द्वेधा वेदान्ते, शक्तिः लक्षणा च। उदाहरणार्थं घट इति पदस्य पृथुबुध्नोदराद्याकृति विशिष्टे पदार्थे शक्तिः वर्तते। तस्मात् घटमानया इत्युक्ते कश्चित् गत्वा पृथुबुध्नोदराद्याकृति विशिष्टं घटमेव आनयति। सत्यं न तु पटम् आनयति। कुतः एवं घटम् आनयतु इत्युक्ते तमेव पदार्थं कुतः आनयति इति पृष्टे घटः इति शब्दस्य शक्तिः तत्रैव अस्ति इति कृत्वा अस्य पदस्य अत्रैव शक्तिः कथम् इत्यत्र तु अनेके उपायाः सन्ति। व्याकरण आप्तवाक्यकोशाद्व्यवहारतश्च इत्येवम् एकः श्लोकः एव दीपिकायाम् अस्माभिः द्रष्टुं शक्यते। प्रकृते तु लक्षणाविषयकः विचारः कर्तव्यः। यतोहि तत्त्वमसि इत्यत्र अभेदसंसूचनार्थं काचित् लक्षणा स्वीकृता। का सा लक्षणा इत्युक्ते भागत्यागलक्षणा। का लक्षणा? भागत्यागलक्षणा अर्थात जहदजह लक्षणा। तत्र लक्षणायां त्रैविध्यमस्ति। लक्षणा च त्रिविधा, जहल्लक्षणा, अजहल्लक्षणा, जहदजहल्लक्षणा च। जहल्लक्षणा नाम का? जहति स्वार्थं यत्र सा लक्षणा भवति जहत्स्वार्था लक्षणा। उदाहरणार्थं गंगायां घोषः। गंगा इति शब्दस्य संपूर्णतया यः शक्यार्थः अस्ति प्रवाहः इत्यर्थः, तमर्थं संपूर्णतया परित्यज्य अस्माभिः कुत्र लक्षणा स्वीक्रियते? तीरे लक्षणा स्वीक्रियते। तर्हि तीरम् अथवा तटम् इति किं जातं? लक्ष्यं जातं। लक्षणायाः विषयः लक्ष्यं भवति। इतोपि एकं लक्षणं कथयितुं शक्यते लक्षणायाः विषये। शक्यसम्बन्धो लक्षणा। शक्यः अर्थः कः? प्रवाहः। तत्सम्बन्धः कुत्र अस्ति? तटे अस्ति। अतः कृत्वा शक्यसम्बन्धः कः? तटः। तत्र लक्षणा स्वीकृता इति कारणतः तटम् इति लक्ष्यं भवति। प्रकृते इदानीं प्रवाहार्थः कोऽपि
अत्र अन्तर्निहितः अस्ति वा नास्ति सम्पूर्णतया परित्यज्य एव अस्माभिः प्रवाहार्थः स्वीकृतः अस्ति इति हेतोः अत्र कीदृशी लक्षणा वर्तते जहल्लक्षणा वर्तते जहल्लक्षणा केवलं द्वितीया लक्षणा अस्ति अजहल्लक्षणा यत्र स्वार्थम अपरित्यज्य एव लक्षणा स्वीक्रियते सा लक्षणा एव अजहल्लक्षणा उदाहरणार्थं किं छत्रिणो यान्ति राजा तत्र छत्री अस्ति सः केवलं गच्छन् अस्ति इति नास्ति राज्ञः पार्श्वे अन्येपि सैनिकाः प्रजाः गच्छन्तः सन्ति मार्गे एवं चिन्त्यताम् तत्र छत्री कः छत्रं कस्य कृते केवलं गृहीतं राज्ञः कृते केवलं गृहीतं तथापि छत्रिणो यान्ति इत्यनेन के गृह्यन्ते छत्रिणः इत्यनेन प्रजाः अपि गृह्यन्ते राजा अपि गृह्यते तर्हि छत्री इत्यनेन यः साक्षात् गृहीतव्यः राजा तमपि अन्तर्भाव्य अन्ये अपि अत्र गृह्यन्ते इति हेतोः शक्यार्थः यः राजा छत्री इति शब्दस्य तमपि अन्तर्भाव्य अन्ये अपि अत्र गृह्यन्ते इति हेतोः अत्र कीदृशी लक्षणा छत्रिणो यान्ति इत्यत्र अजहल्लक्षणा अस्तु वा तदनन्तरं विद्यते जहदजहल्लक्षणा अत्र किं भवति एकः अंशः परित्यक्तः अपरः अंशः तु विद्यते एव तादृशी लक्षणा जहदजहल्लक्षणा अथवा भागत्यागलक्षणा इति वा कथयितुं शक्यते उदाहरणार्थं वयं पश्यामः सोऽयं देवदत्तः सोऽयं देवदत्तः इत्यत्र तत्शब्देन किमुच्यते तद्देश तत्काल विशिष्टः देवदत्तः उच्यते अयम् इति शब्देन कः उच्यते एतद्देश एतत्काल विशिष्टः देवदत्तः उच्यते अत्र इदानीं तद्देश तत्कालावच्छिन्नत्वम् अनन्तरम् एतद्देश एतत्कालत्वञ्च परित्यज्य देवदत्तमात्रम् अत्र लक्ष्यीक्रियते इति हेतोः एकस्य भागस्य परित्यागपूर्वकं केवल देवदत्तमात्रे अत्र लक्षणा स्वीकृता इति इयमेव लक्षणा का भागत्यागलक्षणा सम्पूर्णतया स्वार्थः परित्यक्तो वा अत्र नास्ति तर्हि भागतः एव परित्यक्तो एकेन अंशेन केवलम् अत्र स्वार्थः परित्यक्तः अस्ति तर्हि एकः यः अंशः परित्यक्तः एकः अंशः परित्यक्तः अपरः अंशस्तु तथैव अत्र अस्माभिः गृहीतं किं देवदत्तमात्रम् अतः केवलस्य एकस्य भागस्य परित्यागपूर्वकं यत्र लक्षणा स्वीक्रियते सा लक्षणा एव भागत्यागलक्षणा इति उच्यते एवं प्रकृतेऽपि तत्त्वमसि इत्यस्मिन् दार्ष्टान्तिके महावाक्ये अपि भागत्यागलक्षणा एव स्वीकृता अभेदसंसूचनार्थम् अभेदं वक्तुं कथं भागत्यागलक्षणा स्वीकृता तत् इत्यस्य कः अर्थः सर्वज्ञत्वादि विशिष्टं चैतन्यं त्वम् इत्यस्य कः अर्थः अल्पज्ञत्वादि विशिष्टं चैतन्यम् अथवा इतोपि अर्थः वक्तुं शक्यते समष्ट्यज्ञानोपहितं चैतन्यं तत् शब्दस्य अर्थः वाच्यार्थः त्वं शब्दस्य कः वाच्यार्थः अल्पज्ञत्वादि विशिष्टं चैतन्यम् अथवा व्यष्टि अज्ञानोपहितं चैतन्यम् अस्तु तत्र इदानीं
एकः अंशः केवलं परित्यज्यते। कः सः अंशः? सर्वज्ञत्वम् अल्पज्ञत्वं च विषयौ यौ वर्तेते तयोः केवलं निवृत्तिपूर्वकं चैतन्यमात्रे लक्षणा या स्वीक्रियते सा एव लक्षणा अत्र भागत्यागलक्षणा इति उच्यते, अथवा जहदजहल् लक्षणा इति उच्यते। अवगतम्? तर्हि अत्र तत्त्वमसि इति महावाक्यस्य यः अर्थः तात्पर्यार्थः चैतन्यमात्रम् अथवा अभेदः इति तम् अर्थं प्राप्तुं वयं सम्बन्धत्रयम् अत्र चिन्तितवन्तः। तत्र प्रथमः सम्बन्धः पदयोः सामानाधिकरण्यं, द्वितीयः सम्बन्धः अस्ति पदार्थयोः विशेषणविशेष्यभावः, तृतीयः भावः अस्ति लक्ष्यलक्षणभावः इति। एवं लक्ष्यलक्षणभावेन अस्माभिः अत्र तात्पर्यार्थः यः अभेदः सः अत्र प्राप्तः। तर्हि तत्त्वमसि इत्यनेन किमुच्यते इति कोऽपि पृच्छति चेत् वाच्यार्थः भिन्नः अस्ति, लक्ष्यार्थः तु भिन्नः अस्ति। लक्ष्यार्थस्तु अभेदः, अर्थात् तात्पर्यार्थः तु अभेदः, तात्पर्यार्थस्तु ऐक्यम् एव वर्तते इति भवद्भिः एवं वक्तुं शक्यते। एवं रूपेण लक्षणायाः त्रैविध्यम् अनन्तरं किं तत्त्वमसि इति महावाक्यस्य तात्पर्यार्थश्च लक्ष्यलक्षणभावपुरस्सरं कथमस्माभिः बोद्धुं शक्यते इत्येतच्च अस्माभिः अद्य दृष्टम्। इतः परं पङ्क्तिं पठामः, तत्तु श्वः भवति।